उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्दकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंज्ञः पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थि लभते विद्यां धनार्थि लभते धनं पुत्रार्थि लभते पुत्रान् मोक्षार्थि लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टोभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः सङ्कटनाशन गणेशस्तोत्रम् ॐ गं गणाधिपतये नमः जय बोलो गणेश महाराज की जय ओ गोज्ज गणपय्य नी बंटु नेनय्य उंड्राळ्ळ मीदिकी दंडु पंपु కమ్మని నేయును కడుముద్ద పప్పును బొజ్జ విరగ గదినుచు పొరలు కొలునుచు జయమంగళం నిత్య శుభమంగళం శ్రీ గణనాథునికి జయమంగళం నిత్య శుభమంగళం పార్వతీ తనయునికి జయమంగళం నిత్య శుభమంగళం సిద్ధి బుద్ధి గణేశునికి జయమంగళం నిత్య శుభమంగళం జయమంగళం నిత్య శుభమంగళం जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की गणपति बप्पा मोरिया गणपति बप्पा मोरिया ओम गम गणाधिपतये नमः।